श्लोक कराग्रे वसते लक्ष्मी करमध्ये सरस्वती करमूले स्थिता गौरी प्रभाते करदर्शनम् प्रभात श्लोक कराग्रे वसते लक्ष्मी करमध्ये सरस्वती करमूले स्थिता गौरी प्रभाते करदर्शनम् प्रभाविन्दप्रभ प्रभाते करदर्शनम् प्रभात भूमि श्लोक समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नि नमस्तुभ्यं पादस्पर्शं क्षमस्व मे सूर्योदय श्लोक ब्रह्मस्वरूपमुदये मध्याह्ने तु महेश्वरं साहं ध्यायेत् सदा विष्णुं त्रिमूर्तिं च दिवाकरम् स्नानश्लोकः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सन्निधिं कुरु नमस्कार श्लोक त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या प्रवीणं त्वमेव सर्वं मम देव देव भस्मधारण श्लोक श्रीकरं च पवित्रं च शोकनिवारणम् लोके वशीकरं पुंसां भस्मं त्रैलोक्यपावनम् भोजनपूर्वश्लोकाः ब्रह्मार्पणं ब्रह्महवि ब्रह्मादौ भोजनपूर्वश्लोकाः ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यम् ब्रह्मतं वा समाधिनः अहम् अभूत्वा प्राणिनां देहमाश्रित प्राणपान समायुक्त पचाम्यं चतुर्विधम् अन्नपूर्णे सदा पूर्णे शङ्कर प्राणवल्लभे अहं भूत्वा भूत्वा प्राणिनां देहमाश्रित प्राणपान समायुक्त पचाम्यन्नं चतुर्विधम् अन्नपूर्णे सदा पूर्णे शङ्कर प्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं दीक्षां देहि च पार्वती त्वदीयं पद गोविन्द तुभ्यमेव समर्पये गृहाण सुखो भूत्वा प्रसीद परमेश्वर त्वदीयं गोविन्द तुभ्यमेव समर्पये गृहाण सुखो भूत्वा प्रसीद परमेश्वर भोजन
మరణానంతరశోకక అగస్త్యంత శమించపడబాలనం ఆహార పరిణామార్థం స్మరామి చ వృకోదరం సంధ్యాదీపదర్శన శ్లోక దీపజ్యోతి పరం బ్రహ్మ దీపజ్యోతిర్జనార్దన దీపో హరతు మే పాపం దీపజ్యోతి నమోస్తుతే శుభం కరోతి కళ్యాణం ఆరోగ్యం ధన సంపద శత్రుబుద్ధి వినాశాయ దీపజ్యోతిర్నమోస్తుతే నిద్రాశ్లోక రాముస్కంధం హనుమంతం శయనే యస్మరే నిత్యం దుస్వప్నస్తస్య నశతి అపరాధ క్షమాపణ స్తోత్రం అపరాధ సహస్రాణి క్రియంతే హర్నిశం మయా దాసోయమితి మాం మత్వా క్షమస్వ పరమేశ్వర కరచరణకృతం కర్మం కర్మవాక్కాయజం కర్మం శ్రవణనయనజం కర్మం మానసం విహితమవిహితం అవిహితం సర్వమేతత్ క్షమస్వ శివ శివ కరుణాబ్ధే శ్రీ మహాదేవ శంభో కాయేన వాచా మనసేంద్రియైవా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి దేవతా స్తోత్ర కార్యప్రారంభ స్తోత్ర శుక్లాంబరధరం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే యస్య త్విరతా వక్తాద్యాః కారిషజ్యాః పరశశతం విఘ్నం విఘ్నం తు సతతం తమాశ్రయే గణేశ స్తోత్రం వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురు మే దేవా సర్వకార్యేషు సర్వదా అగజానన పద్మార్కం గజానన మహర్నిశం అనేకదం తం భక్తానాం ఏకదం తముపాస్మహే విష్ణు స్తోత్రం శాంతాకారం భుజగశయ విష్ణు స్తోత్రం శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాధారం గగన సదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం కార్తికేయం వందే విష్ణుం భవభయహరం సర్వలోకైకనాథం గాయత్రి మంత్రం ఓం భూర్భువః భర్గోదేవస్య ధీమహి ధియో యో నః
शिवस्तोत्रं त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयवर्जो वन्दे शम्भुं उमापतिं सुरगुरुं जगतगत्कारणं वन्दे पन्नगभूषणं शशिधरं पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं मुकुन्दप्रियं वन्दे भक्तजनाश्रयं सवरदं शिवं शङ्करम् सुब्रह्मण्यस्तोत्रं शक्तिहस्तम् शिखिवाहं षडाननं दारुणं रिपुरोगघ्नं भावये कुक्कुटध्वजं स्कन्दं षण्मुखं देवं शिवतेजं चतुर्भुजं कुमारं स्वामिनाथं तं कार्तिकेयं नमाम्यहम् गुरुश्लोक गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः हनुमस्तोत्रः मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमताम् वातात्मजं शिवदं मुख्यं श्रीरामदूतं शिरसा नमामि बुद्धिर्बलं मे निर्भयत्वमरोगता अजाड्यं च हनुमस्मरणात् भवेत् जयत्यति बलो रामो लक्ष्मणस्य महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः जयत्यति बलो रामो लक्ष्मणस्य महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः श्रीरामस्तोत्रम् श्रीराम राम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीरामचन्द्र श्रितपारिजात समस्त कल्याण गुणाभिराम सीतामुखं बुरुहाचञ्चरीको निरन्तरं मङ्गलमातनोतु श्रीकृष्णस्तोत्रम् मन्दारिजात समस्त कल्याण गुणाभिराम सीतामुखं बुरुहाचञ्चरीको निरन्तरं मङ्गलमातनोतु श्रीकृष्णस्तोत्रं मन्दामुलिर्मन्दनाभिरामं मन्दमुभु बिम्बाधरा पूरितवेणुनादं मन्दमुभुं गोपी जनमध्यसंस्थं गोपं भजे गोकुलपूर्णचन्द्रं गरुडस्वामी स्तोत्रम् कुङ्कुमाङ्कितवर्णाय कुन्देन्दु धवलाय च विष्णुवाहनमस्तुभ्यं पक्षिराजाय ते नमः दक्षिणामूर्तिस्तोत्रम् कुङ्कुमाङ्कितवर्णानां भिषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः दक्षिणामूर्तिस्तोत्रम् गुरवे सर्वलोकानां
भिषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। सरस्वती श्लोक सरस्वती नमः। सरस्वती श्लोकः सरस्वती नमस्तुभ्यं कामरूपिणी। विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। कुन्देन्दु तुषारहारधवल या शुभ्रवस्त्राववृता या वीणा वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्मच्युतशङ्कर प्रभृतिभिः देवैः सदा पूजिता। सा मां पातु सरस्वती भगवती निःशेषजाड्यापहाय। लक्ष्मी श्लोकः लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां पाघरदीपाङ्कुरां श्रीमन्मन्धकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वाग्गवीं कुन्दप्रियाम्। दुर्गा देवी स्तोत्रं सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते त्वयेभ्यस्ताहि नो देवी दुर्गा देवी नमोऽस्तुते। त्रिपुरसुन्दरी स्तोत्रम् ओङ्कारपञ्जरशुकी उपनिषदुद्यानकेलिकलकण्ठी आगमविपिनमयूरी आयामन्तर्विभावये गौरीं देवी श्लोकः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। देवी श्लोकः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। वेङ्कटेश्वर श्लोका श्रियकान्ताय कल्याणनिधये निधये निधये धिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। दक्षिणामूर्तिश्लोक गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। दक्षिणामूर्तये नमः। बौद्धप्रार्थना बुद्धं शरणं गच्छामि धर्मं शरणं गच्छामि संघं शरणं गच्छामि। शान्तिमन्त्रम् असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्ति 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 शान्तिमन्त्रम् असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतं गमय। ॐ शान्ति शान्ति शान्ति। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 ॐ सर्वेषां स्वस्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां पूर्णं भवतु सर्वेषां मङ्गलं भवतु ॐ शान्ति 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 ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा भवतु ॐ शान्ति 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 शान्तिमन्त्रम् असतु मा सद्गमया तमसु मा ज्योतिर्गमय मृत्योर्ममा अमृतङ्गमया ॐ शान्ति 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 सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 सर्वेषां स्वस्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां पूर्णं भवतु सर्वेषां मङ्गलं भवतु ॐ शान्ति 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 ॐ सहनावतु ससनो भुनक्तु सर्वेषां शान्तिर्भवतु तेजस्विनावधीतमस्तु मा भवतु ॐ शान्ति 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 ॐ सहनावतु सनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा भवतु ॐ शान्ति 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 स्वस्ति मन्त्रा स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीं महीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु।